पठामि। विशेषेण राज्ञां विरला हि तेषाम् उपदेष्टारः प्रतिशब्दकैव राजवचनम् अनुगच्छति जनो भयात् उद्दामतर्पश्वयथुस्थगितश्रवणविवराश्च उपदिश्यमानमपि ते न शृण्वन्ति शृण्वन्तोऽपि च गजनिमीलितेन अवधीरयन्तः खेदयन्ति हितोपदेशदायिनो गुरून् अहङ्कारदाहज्वरमूर्च्छान्धकारिता विह्वला हि राजप्रकृतिः अलीकाभिमानोन्मादकारीणि धनानि राज्यविषविकारतन्द्रीप्रदा राजलक्ष्मीः। इदानीं राजलक्ष्मीः इति प्रयोगः कृतः। तदनन्तरं राजलक्ष्मीः इति प्रयोगसमनन्तरं लक्ष्म्याः स्वरूपं वर्णयति। एतदपि बहु रमणीयमस्ति। अत्र उत्प्रेक्षालङ्कारः, उत्प्रेक्षा इति अलङ्कारः श्रुतो वा? उत्प्रेक्षायमुच्यते। अत्र उत्प्रेक्षा त्रिधा भवति, हेतुत्प्रेक्षा, फलोत्प्रेक्षा, वस्तुत्प्रेक्षा इति। सामान्यतः एकं लक्षणं वदामि। उत्प्रेक्षोन्नीयते यत्र उत्प्रेक्षोन्नीयते यत्र हेत्वादिर्निह्नुतिं विना हेत्वादिर्निह्नुतिं विना हेत्वादिर्निह्नुतिं विना त्वन्मुखश्रीकृते नूनं त्वन्मुखश्रीकृते नूनं त्वन्मुखश्रीकृते नूनं पद्मैर्वैरायते शशी पद्मैर्वैरायते शशी पद्मैर्वैरायते वैरायते पद्मैर्वैरायते शशी इति वर्णयति कविः। इदानीं तत्र स्वभावतः प्रकृत्या कश्चन विषयः जायते लोके, तं विषयमादाय अनेन हेतुना एव एतद् भवति इति यदा कविः वर्णयति तदानीम् उत्प्रेक्षा इत्युच्यते। तत्र दृष्टान्तः एवं भवति। त्वन्मुखश्रीकृते नूनं, श्रीः नाम तत्र सौन्दर्यम् इति स्वीकुर्मः। अत्र सौन्दर्यमपि लक्ष्मीः इत्युक्ते खलु, सौन्दर्यलक्ष्मी। त्वन्मुखश्रीकृते, इदानीं रात्रौ यदा सूर्यः अस्तं गच्छति तदानीं विकसितपद्मं यदासीत् तत् पुनः मुकुलितं भवति। अयं स्वभावः। परन्तु कविः वर्णयति चन्द्रमाः त्वन्मुखश्रीकृते इत्युक्तौ काञ्चन कन्यामुद्दिश्य वदति। People started using lotus as simile to your face. Chandra did not like, therefore he made the lotus. See, lose their charm. त्वन्मुखश्रीकृते नूनं पद्मैः वैरायते. See, vairayate means he actually started putting a quarrel and made them lose their charm. इति कथयति। अत्र उत्प्रेक्षा इत्युच्यते। fantasizing something. तत्र उत्प्रेक्षा अलङ्कारः इति उच्यते। तद्वदेव अत्रापि पूर्णतया न अवगमः। इदानीं स्वभावतः कश्चन विशेषः वर्तते यत् सूर्योदये इति विकसति कुसुमम्, अस्तमये च पुनः अस्तं गच्छति इत्येवं रूपेण। परन्तु कविः इदानीं कथयति चन्द्रस्य उदयः भवति तदानीं
तत्र पद्मस्य शोभा सर्वथा अपगता भवति। इदानीं तत्र चन्द्रः त्वया सह वैरायते इति कथयति। So he has picked up enmity with you. So in order to just see that he will become the object of comparison and not you, of the beauty of her face. Iti tatra utpreksha. So you just try to fantasize something. तन्मुख श्रीकृते नूनम् श्लोकस्य अन्तिमभागः पद्मैर्वैरायते शशी शशी इति कथं शशः इव दृश्यते विशिष्टं तत्र शशः अन्तरे दृश्यते। एवम् इनि प्रत्ययः मतुबर्थे इनि प्रत्ययः भवति। शशः अस्मिन् अस्ति इति शशी इति। तदस्यास्त्यस्मिन् इति मतुः। तदस्त्यास्त्यस्मिन् इति मतुः सूत्रम्। तत् अस्य अस्ति तत् अस्मिन् अस्ति इत्यस्मिन् मतुः प्रत्ययः। तस्मिन्नेव अर्थे इनि प्रत्ययः भवति। शशी हालाहलं नैव विषम् इति श्लोकः अपि उत्प्रेक्षालङ्कारः। वदतु पद्यं वदतु। हालाहलं नैव विषं विषं रमाम् अग्रे श्लोकस्य उत्प्रेक्षैव तत्र हालाहलं पीत्वा शिवः जागरितः श्लोकस्थान् पदान् अहं न स्मरामि शब्दान् किन्तु अर्थः तदेव हालाहलं नैव विषम् इति तत्र निह्नवः क्रियते तत्र नास्ति अत्रैव वर्तते। आलोकयतु तावत् कल्याणाभिनिवेशः आलोकयतु तावत् कल्याणाभिनिवेशः आलोकयतु तावत् कल्याणाभिनिवेशः लक्ष्मीमेव प्रथमम् इयं हि सुभटखड्गमण्डलोत्पलवन विभ्रमभ्रमरी लक्ष्मीः क्षीरसागरात् पारिजातपल्लवेभ्यो रागम् इन्दुशकलात् एकान्तवक्रताम् उच्चैः श्रवसः चञ्चलताम् कालकूटात् मोहनशक्तिम् मदिरायाः मदम् कौस्तुभमणेः अतिनैष्ठुर्यम् इत्येतानि सहवासपरिचयवशात् विरहविनोदचिह्नानि गृहीत्वेव उद्गता अत्र उत्प्रेक्षायां कदाचित् एव शब्दप्रयोगः भवति।
अत्र कथयति लक्ष्मीः उद्गता. Udgata means emerged out. Okay? Just came out. कुतः इयं लक्ष्मीः उद्गता इत्युक्तौ आदौ एव पदप्रयोगः वर्तते क्षीरसागरात् इति. इयं लक्ष्मीः क्षीरसागरात् उद्गता इति कथयति. ततः प्राग् एकं वाक्यम् आलोकयतु तावत् कल्याणाभिनिवेशः लक्ष्मीमेव प्रथमम्. तत्र एकं पद्यमस्ति. सहवासपरिच्छवेशात् इति इदं पदम् इदं पद्यं स्मारयति. संसर्गतो जायते. प्रायेणाधम मध्यमोत्तम गुणः संसर्गतो जायते. वदतु. प्रायेणाधम मध्यमोत्तम गुणः संसर्गतो जायते. कश्चन पुरुषः उत्तमगुणः, कश्चन पुरुषः मध्यमगुणः, कश्चन पुरुषः अधमगुणः. तत्र कविः कथयति प्रायेण, by and large, प्रायेण अधमगुणो वा उत्तमगुणो वा मध्यमगुणो वा पुरुषः संसर्गतो जायते. by his association he becomes. तदर्थं दृष्टान्तत्रयं कथयति. संतप्तायसि संस्थितस्य पयसः संतप्तायसि संस्थितस्य पयसः नामापि न ज्ञायते मुक्ताकारतया तदेव नलिनी पत्रस्थितं राजते. स्वात्यां सागरशुक्तिमध्यपतितं तन्मौक्तिकं जायते. प्रायेणाधम मध्यमोत्तमगुणः संसर्गतो जायते. किं कथयति. जलबिन्दुः यदा संतप्तायसि, अयो नाम संतप्तायसि पतति चेत् किं भवति. तस्य स्वरूपमेव न ज्ञातुं शक्यते. पतितमिति आगमनवेलायामेव कदाचित् तत्र भवति. तदर्थं कथयति संतप्तायसि संस्थितस्य पयसः नामापि न ज्ञायते. Before you doing dosa, if you just put this fellow will sprinkle some water. Namapi न ज्ञायते. परन्तु तदेव किं भवति इत्युक्तौ नामापि न ज्ञायते मुक्ताकारतया तदेव
नलिनीपत्रस्थितं राजते. So the same droplet of water just looks like a pearl. मुक्ताकारातया तदेव नलिनीपत्रस्थितं राजते. स्वात्याम् इत्युक्तौ स्वाती नक्षत्रयुक्ते दिने सागरशुक्तिमध्यपतितं तत् मौक्तिकं जायते. It actually turns into pearl. So the same droplet of water, in that instance, if it falls inside this, so it turns into Sagara Shukti Madhyapatitam Tanmuktikam Jayate. Tadvadeva Prayena Adhama Madhyama Uttama Gunaha Samsargato Jayate. Association matters a lot. So that makes a great contribution in shaping you up. कुतः उक्तवान् सहवासपरिचयवशात् इति इदानीं कविः उत्प्रेक्षते. तत्र पश्यतु, आलोकयतु तावत् कल्याणाभिनिवेशः लक्ष्मीमेव प्रथमम्. कल्याणाभिनिवेशः इति कः अत्र उक्तः? चन्द्रापीडः. कल्याणाभिनिवेशः इत्युक्तौ he is just eulogizing him. कल्याणाभिनिवेशः. So one who is devoted, तत्रैव अभिनिवेशः इत्युक्तौ नितराम् आसक्तिः. कल्याणविषये यस्य नितराम् आसक्तिः वर्तते सः कल्याणाभिनिवेशः इति उच्यते. So भवान् कल्याणाभिनिवेशः. अतः इदानीं लक्ष्म्याः स्वरूपं वर्णयामि. तत् प्रथमतः पश्यतु. आलोकयतु. So आलोकयतु तावत्. It is like this. Suppose you are going to interact with somebody. So if you know the other person quite well, यदि सः तादृशं सन्दर्भं स्वीकुर्मः. तस्य सविधे यदा त्वया गम्यते तर्हि इमे विषयाः मनसि स्थापयितव्याः इति आदौ उपदिश्यते खलु. येन सङ्कटे न पतितो भवेत्. अतः तदर्थम् एवं कथयति, लक्ष्मीमेव प्रथमाम् आलोकयतु. सा कथम् उत्पन्ना इति. किमर्थं कल्याण समये लक्ष्मी? कल्याणसमये इति न, कल्याण अभिनिवेशः इत्युक्तौ, so you are concerned about becoming good. So you इत्युक्तौ चन्द्रापीडम् उद्दिश्य कथयति. त्वं कल्याणाभिनिवेशः. कल्याणम् अन्येभ्यः कारयितुं यस्य इच्छा वर्तते. राजानः एवं भवन्ति. एवं लक्ष्मी इत्युक्तौ पर्सानिफिकेशन्. लक्ष्मी इति देवता कथम् उत्पन्ना इति तां कथां मनसि निधाय इदानीं वर्णयति. सो तादृशः सः लक्ष्मीम् आलोकयतु. राज्यलक्ष्मीः इति पूर्वम् उक्तवान्. अनन्तरं झटिति लक्ष्म्याः एव वर्णनं करोति. सा कथम् उत्पन्ना इति एवं रूपेण. इदानीं लक्ष्म्याः एव अग्रे वर्णनं भवति. आलोकयतु तावत् कल्याणाभिनिवेशः लक्ष्मीमेव प्रथमम्. इयं हि एषा पूर्वपीठिका. कथं लक्ष्मी उत्पन्ना? इयं हि सुभटखड्गमण्डलोत्पलवनविभ्रमभ्रमरी लक्ष्मी. सुभटखड्गमण्डल उत्पलवन विभ्रम भ्रमरी. Amazing description. भ्रमरी इत्युक्तौ हनी बी. तत्र विभ्रम भ्रमरी, the wandering honey bee. कुत्र भ्रमति इत्युक्तौ उत्पलवने भ्रमति. तच्च उत्पलवनं कीदृशम् इत्युक्तौ
Subhata-khadga-mandala. Subhata-khadga-mandala, this is a description. So where people are fighting with each other. You understand? Subhataha. It is like this. So stock market. So within one fraction of a second, everybody will be fighting. You see? Tadvat. Subhata Khadga Mandala. Okay. Subhata Khadga Mandala Utpalavana Bhramari. So Subhatanam Khadgam. See, Subhata means well-equipped warriors. Okay. They are all just waiting for the opportunity. Okay, to put their sword. Subhata Khadgala Tadeva Mandalam. Okay. So Tadris Tadeva Utpalavanam iti varnyate. Subhata Khadganam Mandalameva Utpalavanam. Utpala Rupa Vanam. Utpala iti Pushpasya Nama. Okay. So Subhata Khadga Mandalotpalavanam. Okay. So the cluster of lotuses that you find. Okay. So this circle of swords and the lotuses. Yate sarve yatha bhavanti tadvat lotus api bhavati iti krutva tatra bhramati iyam bhramari. See, Lakshmi iti bhramari tatra bhramati iti. Subhata khadga mandalotpalavana vibhrama bhramari Lakshmi. So iyam Lakshmi kutaha nishpanna इत्युक्तौ क्षीरसागरात् इति कथयति. अत्र पश्यतु लक्ष्मीः क्षीरसागरात् उद्गता इति पदत्रयम् इतरत् सर्वं वर्णयति. ओके. तत्र कुत्र एषा लक्ष्मीः भ्रमति इत्युक्तौ तत्रैव भ्रमति. वेर् पीपल् आर् फैटिङ्ग् वित् ईच् अदर्. ओके. तत्र सम्बन्धं न अवगच्छामि. लक्ष्मी तत्र कथं तत्र भवति इत्युक्तौ खड्गमण्डल मध्ये कथम् इति. Very simple. I'll tell you. So you just think of, suppose you discover a quarry of gold mine. So then you will find all of the fellows fighting with each other. This has to be obtained by me, this has to be obtained by me, this has to be obtained by me. So tadrishaha purushaha idanim subhata khadgadharinaha. Nyayate va? So this fellow wants to finish the other fellow. Tatraiva esha lakshmihi bhramati iti varnayati. Yatra dhanam asti. Yatra dhanam asti tatra subhata khadga mandala utpalavana bhramari. तत्र दृष्टान्तद्वयमस्ति. रूपकमेव एतत्. सुभटखड्गमण्डलमेव उत्पलवनम्. सुभटखड्गमण्डलमेव उत्पलवनम्. तत्र विभ्रमभ्रमरीयम्. सो भ्रमरी लक्ष्मीः. तत्र भ्रमति इयं लक्ष्मीः. She wanders around that. So एकरूपकम् अन्यरूपकं तत्र बहु भवितुमर्हति. सुभटखड्गमण्डलोत्पलवन विभ्रम भ्रमरी लक्ष्मीः. इयं लक्ष्मीः. अत्र तु अस्मिन् वाक्ये रूपकद्वयं. भ्रमरी एव लक्ष्मीः. एतद् मण्डलमेव उत्पलवनं. तत्र भ्रमति इति. सुभटखड्गमण्डलोत्पलवन विभ्रम भ्रमरी लक्ष्मीः. सर्वत्र अत्र तत्र अलङ्कारः द्विधा भवति. शब्दालङ्कारः अर्थालङ्कारश्च इति. तत्र शब्दालङ्कारोऽपि वर्तते, अर्थालङ्कारोऽपि वर्तते. बहुधा प्रयुज्यते. क्षीरसागरात् उद्गता इति अन्वयः. अन्तिमं वाक्यम्, अन्तिमं पदम्. कथम् उद्गता इत्यत्र गृहीत्वेव उद्गता इति कथयति. as if she had carried with her. किं किं गृहीत्वा इति इदानीं बहून् पदार्थान् वर्णयति.
तत्र क्षीरसागरात् पारिजातवृक्षः उत्पन्नः इति कथा वर्तते। क्षीरसागरात् पारिजातवृक्षः उत्पन्नः। इदानीं पारिजातवृक्षस्य कश्चन रागः भवति। रागः नाम कलर्, रेड् कलर्। तत्र पारिजातपल्लवेभ्यो रागं गृहीत्वेव उद्गता। सो पारिजातपल्लवेभ्यः रागं गृहीत्वेव उद्गता। So this raga is used in two senses. Okay. Raga means color. तत्र विद्यमानस्य वर्णस्य रागशब्देन अभिधानं भवति। रागो नाम वयं तु जानीमः, रागद्वेषमदः इत्यत्र अटैच्मेण्ट् इति। तद्गृहीत्वेव उद्गता इति अर्थद्वयं तत्र श्लिष्टमिदं पदम्। पारिजातपल्लवेभ्यो रागम्। महोदय, पारिजातवृक्षः तत्र समुद्रमथनसमये एव उद्गतः अथवा? एवम्। पारिजातपल्लवेभ्यो रागम्। अनन्तरं तत्र इन्दोः तत्र उत्पत्तिः श्रुता। इन्दुः तत्र मासे एकवारमेव तत्र पूर्णः भवति सकृदेव किञ्चित् कालपर्यन्तम्। अन्यासु कथं भवति इत्युक्तौ तत्र शकलः भवति। इट् हेस् सम् कर्वर्ड् नेचर्, ज्ञायते वा? वक्र एव भवति। इन्दुः वक्रता इन्दौ दृश्यते। अतः इन्दौ विद्यमानवक्रतां गृहीत्वा गता। वक्रतां गृहीत्वा गता। वक्रता इत्युक्तौ क्रूकेड्नेस्। इयं लक्ष्मीः। These fellows have to have crooked mind, then only you can do business. Otherwise न भवति। कदाचित् कश्चित् उक्तवान्, there is one writer called S. Gurumurthy. He writes in Indian Express very well. कदाचित् सः गृहमागतः, तेन सह भाषणं क्रियमाणम् आसीत्। तदानीं सः वदति, business means crookedness. So without that you cannot run business. इति सः अब्रवीत्। अतः इन्दुशकलात् एकान्तवक्रताम्। एकान्तशब्देन एक्स्ट्रीम् इति वक्तव्यम्। So that which is definitely associated, extremely associated, उभयथा। इन्दुशकलात् एकान्तवक्रताम्। Then उच्चैः श्रवसः चञ्चलताम्। उच्चैः श्रवः इति अश्वस्य नाम। अश्वस्य अयं स्वभावः चञ्चलता। अत एव तत्र एवं संस्थाप्य चालयन्ति अश्वं। Just gets distracted. अतः तद्वत् उच्चैः श्रवसः चञ्चलताम्। Not being steady. Steady, S-T-E-A-D-Y. उच्चैः श्रवसः चञ्चलताम्। सर्वत्र गृहीत्वेव उद्गता, as if she has carried इति। लक्ष्मी वक्रता कथं भवति? लक्ष्मीः, it generates in you. परन्तु तत्र चञ्चलतां तु लक्ष्मीः स्वभावः एव। कदाचित् तिष्ठति, कदाचित् न तिष्ठति, को वा जानीयात्। All the more true with stock fellows. चञ्चलताम् सर्वं भ्रमात्मकम्। उच्चैः श्रवसः चञ्चलताम्। Then कालकूटात् मोहनशक्तिम्। So कालकूटः नाम विषः। So विषस्य अयं स्वभावः येन मुह्यति, सः मोहितो भवति। तद्वत् लक्ष्मीः अपि यदा प्रविशति तदानीं येन मोहयति। न अवगच्छामि।
कथं मुह्यति भवति तत्र विषं Deluded state. पीत्वा That the विषस्य संसर्गः यदा भवति तदानीं वयं पुरुषः मुह्यति तद्वत् लक्ष्मीः अपि येनं मोहयति अतः कालकूटात् मोहनशक्तिं मदिरायाः मदं कौस्तुभमणेः अतिनैष्ठुर्यम्. So it is atinaišthuriyam means something which is very hard. Very hard. अहं कदाचित् दृष्टवान् तत्र एवं भवन्ति धनिकानां विषये कदाचित् दृष्टं कश्चन आगत्य पादयोः पतित्वा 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 बहुवारं करोति प्रार्थनां करोति अयं निश्चरितः भवति निष्ठुरः भवति अतिनैष्ठुर्यम् इत्येतानि. That's where the punch is. Viraha vinoda chinnhani means parting mementos. See, viraha kale vinoda chinnhani. Vinodartham diyamanani chinnhani. So memento is the group. So from these fellows, this Lakshmi carried Sahavasa Parichaya Dusha. Sahavasa Parichaya Vashat. Etepi tatha nishpannaha, kimapi nishpanna. Tatha Sahavasa Parichaya Vashat. Grihitveva Udgata. See, as if she has Ateva Udpreksha. Vastutaha Nasvikritavati. Vastutaha Chandraha Navairayate. पद्मानां विकसनं वा संकोचो वा स्वतः भवति परन्तु कविः वर्णयति यतः चन्द्रः वैरायते अतः संकुचाः भवन्ति संकुचिताः भवन्ति इति वर्णनं. The closing of lotuses is fancied by the poet as if because of the moon fighting with her. तद्वदेव अत्र वस्तुतः न गृह्णाति परन्तु सहवासपरिचयवशात् गृह्णातीव गृहीत्वेव उद्गतः. पुनः सकृत् पठामि. आलोकयतु तावत् कल्याणाभिनिवेशः लक्ष्मीमेव प्रथमम्. इयं हि सुभटखड्गमण्डलोत्पलवनविभ्रमभ्रमरी लक्ष्मीः क्षीरसागरात् पारिजातपल्लवेभ्यो रागम् इन्दुशकलात् एकान्तवक्रताम् उच्चैः श्रवसः चञ्चलताम् कालकूटात् मोहनशक्तिं मदिरायाः मदं कौस्तुभमणेः अतिनैष्ठुर्यम् इत्येतानि सहवासपरिचयवशात् विरहविनोदचिह्नानि गृहीत्वेव उद्गता. अतः अत्र प्रधानतया उत्प्रेक्षालङ्कारः, मध्ये अवान्तरतया श्लेषः, अवान्तरतया च रूपकम् एवं रूपेण. श्लेषः कुत्र अस्ति? श्लेषः रागः इत्युक्ते रागशब्दात्. महोदय किमर्थं विनोदार्थं किमर्थं तत्र? विनोदो नाम see, in order to make the other fellow happy, why do you give some memento? Gamana samaye, in order to make him little happy and remember you. Tadvat yasha viraha vinoda chinnhani. As if those fellows gave Lakshmi these qualities as mementos. तैः सह एकत्र उषितम्. इदानीं लक्ष्मीः गच्छति इति कृत्वा तैः एतत् प्रदत्तमिव इति वर्णयति. विरहविनोदचिह्नानि गृहीत्वेव उद्गता. See, Pallava has to do with the color. Pallava means tender leaves when they come. The color.
Kisalaya, Pallava, they're all tender. धवलं पल्लव इत्युक्ते वर्णः कलर्. The tender leaves which come out is what is called Pallava. तेषां रागं. रागं. अनन्तरम् अग्रे पुनः लक्ष्म्याः एव वर्णनं बहुत्र भवति इति अग्रे I think it goes on. लक्ष्मी निन्दा निन्दा तु नास्ति वस्तुतः निन्दा एव स्तुतिस्तु अस्माभिः क्रियते. परन्तु लक्ष्मीवान् ये जनाः तेषां लक्ष्मीवन्तः तेषाम् एतादृशाः दोषाः न तु लक्ष्म्यां. नहीं पुरुषाः निर्दुष्टाः. आशयः संसर्गवशात् दुष्टो भवति इति केवलं चन्द्रपीडां बोधयति. तस्याः स्वभावः भवतु दोषाः अपि. वस्तुतः एतत् सर्वं दृश्यते इति सूत्र अस्माभिः एकस्मिन्नेव व्यक्तिविशेषे एते सर्वे दोषाः भवन्ति इति न. भिन्नभिन्नेषु वयं दोषान् पश्यामः. तान् सर्वान् दृष्ट्वा सङ्कलीकृत्य एकत्र ब्रूते कविः. केचन वक्रस्वभावाः भवन्ति, केचन दुष्टस्वभावाः भवन्ति. एवं रूपेण तत्र बहुविधाः दोषाः भवन्ति. केचन मदिरया सर्वदा आसक्ताः भवन्ति. सर्वं दृश्यते खलु. धनं प्राप्तमिति कृत्वा मदिरायाः मोहः भवति. तेन मुग्धो भवति सर्वदा. एतत् सर्वम् अस्माभिः लोके दृश्यते. अतः एतत् सर्वं मनसि निधाय एवं कविः वर्णयति. केचन निष्ठुरा भवन्ति. मदिरा intoxication. So basically he's saying that all the bad qualities of all of this Lakshmi has picked up. लक्ष्मीवतां दोषान् दृष्ट्वा एकत्र वर्णयति. तत्र कथं लक्ष्म्याम् एते दोषाः आगताः? संसर्गवशात् आगताः, अन्यत्र विद्यमानाः, अत्र सङ्क्रान्ताः. न ह्येवं विधम् अपरम् अपरिचितम् न हि एवं विधम् अपरम् अपरिचितम् न हि एवं विधम् अपरम् अपरिचितम् इह जगति किञ्चिदस्ति इह जगति किञ्चिदस्ति इह जगति किञ्चिदस्ति यथा इयम् अनार्या यथा इयम् अनार्या यथा इयम् अनार्या लब्धापि खलु दुःखेन परिपाल्यते लब्धापि खलु दुःखेन परिपाल्यते लब्धापि खलु दुःखेन परिपाल्यते दृढगुणपाशसन्धाननिष्पन्दीकृतापि नश्यति दृढगुणपाशसन्धाननिष्पन्दीकृतापि नश्यति दृढगुणपाशसन्धाननिष्पन्दीकृतापि नश्यति उद्दामदर्पभट सहस्रोल्लासित आशीलता पञ्जरविधृतापि अपक्रमति मदजलदुर्दिनान्धकार गजघनघटा परिपालितापि प्रपलायते न परिचयं रक्षति
न परिचयं रक्षति नाभिजनमीक्षते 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 न रूपमालोकयते न रूपमालोकयते न रूपमालोकयते न कुलक्रममनुवर्तते न कुलक्रममनुवर्तते न कुलक्रममनुवर्तते न शीलं पश्यति न शीलं पश्यति न शीलं पश्यति न वैदग्ध्यं गणयति न वैदग्ध्यं गणयति न वैदग्ध्यं गणयति न श्रुतमाकर्णयति न श्रुतमाकर्णयति न श्रुतमाकर्णयति न धर्ममनुरुध्यते न धर्ममनुरुध्यते न धर्ममनुरुध्यते न त्यागमाद्रियते न त्यागमाद्रियते न त्यागमाद्रियते न विशेषज्ञतां विचारयति न विशेषज्ञतां विचारयति न विशेषज्ञतां विचारयति नाचारं पालयति नाचारं पालयति नाचारं पालयति न सत्यमवबुध्यते न सत्यमवबुध्यते न सत्यमवबुध्यते न लक्षणं प्रमाणीकरोति न लक्षणं प्रमाणीकरोति न लक्षणं प्रमाणीकरोति न हि एवंविधम् अपरम् अपरिचितम् इह जगति किञ्चिदस्ति यथा इयम् अनार्या. So the description of Lakshmi here is anarya, some ignoble women. Okay, iyam anarya. Aryaha to yaha, the one who values all the noble qualities. Saha arya. So asya Bharatadeshasya Aryavartam iti nama. Wherever Aryas reside, okay, highly civilized people. Iti kasmin artha samanga Arya. So iyam anarya iti ado kathayati. Why anarya? See, Aryanam kechana gunavisheshaha bhavanti, ime gunavisheshaha asyam nadrishyate iti kritva iyam anarya iti kathayati. इह जगति किंचिदस्ति यथा इयम अनार्या. In this world you cannot find a person like this. Yatha iyam anarya. Aparam means another. Okay? There is nothing which can be an object of comparison. Okay? So tatha iyam anarya bhavati. So, aparichitam kinchit. इति किंचित् इत्यस्य विशेषणम् एतत् सर्वम्. ओके, अपरम् अपरिचितं न किंचित् अस्ति. इत्युक्तौ परिचितमेव, सर्वेषाम् इदं परिचितम्. इयम् अनार्या सर्वेषां परिचिता एव. ज्ञायते वा? न अपरिचितं किंचित् अस्ति, परन्तु तस्याः स्वभावः कीदृशः इति अग्रे वर्णयति. लब्धापि खलु दुःखेन परिपाल्यते. इयम् अनार्या. एकं पद्यमस्ति. आर्जने रक्षणे दाने व्यये वापि च वस्तुनः दुःखमेव सदा नृणां न धनं सुखसाधनम्. धनं कीदृशम् इत्यत्र आर्जने संपादने दुःखं क्लेशः वर्तते, संरक्षणे क्लेशः वर्तते, दाने क्लेशः वर्तते, व्ययेपि क्लेशः वर्तते. चतुर्था एव खलु. आर्जने रक्षणे दाने व्यये वापि च वस्तुनः दुःखमेव सदा नृणाम्. अतः न धनं सुखसाधनम्. तत्र इदं मनसि संस्थाप्य
लब्धापि खलु लब्धापि खलु इत्युक्तौ अनेन सूचना दीयते लाभे प्रथमतः दुःखम् अस्ति अनन्तरं लब्धापि संरक्षणे क्लेशः भवति अतः लब्धापि खलु इयं दुःखेन परिपाल्यते देन् दृढगुणपाशसन्धाननिष्पन्दीकृतापि नश्यति परिपाल्यते इत्युक्ते तत्र प्रोटेक्टेड दुःखेन परिपाल्यते दुःखेन परिपाल्यते इट्स् नाट् ईज़ी टु प्रोटेक्ट् इट् दुःखेन परिपाल्यते कष्टेन with difficulty. दुःखेन परिपाल्यते दृढगुणपाशसन्धाननिष्पन्दीकृतापि नश्यति अत्र पश्यतु बहूनि पदानि निविष्टानि निष्पन्दीकृतापि इति निष्पन्दीकृता means tightly secured by you by tying. It's a metaphorical usage. Okay. Sandhana nishpandhikrita means the process employed in tying her. बन्धनं यदा क्रियते तदानीं तत्र सौष्ठवम् अपेक्षते कथं बन्धनं क्रियते इत्यत्र केन बन्धनं क्रियते इत्यत्रापि so you may be employing the best technique to tie but then if the thread is not useful then the will be gone अतएव दृढगुणपाश इति कथयति अत्र गुण एव पाशः गुणो नाम अत्र रोप अनन्तरं सन्धानम् इत्युक्तौ द प्रोसेस् आफ् टैङ्ग् सम्यक् so you do that दृढगुणपाशसन्धाननिष्पन्दीकृतापि तथापि नश्यति escapes out इदानीमेव अहं सिङ्गपूर् देशं गतवान् मासात् प्राक् तदानीं कश्चन अब्रवीत् he is a COO of some bank तत्र व्याख्यानं किमपि आसीत् तत्र तन्मित्राणि बहूनि समागतानि सर्वे बैंकर्स् भवन्ति तत्र कैश्चित् अहं एवं सूचितः अयम् एवं वर्तते इदानीम् अस्यां पदव्याम् अस्ति इति तदनन्तरं तस्य गमनानन्तरम् उक्तवान् he was such a brilliant person and he invested in various things and then kept on moving and at one point he became too greedy in investing somewhere and then he almost lost everything that he had completely iti abravit इदानीं मया स्मृतं दृढगुणपाश all his intelligence was used okay initially to grow and finally to lose iti सः अब्रवीत् दृढगुणपाश सन्धाननिष्पन्दीकृतापि because he has been advising everybody to invest finally he lost everything दृढगुणपाश सन्धाननिष्पन्दीकृतापि नश्यति अनन्तरम् उद्दामदर्पभटसहस्रोल्लासित आसीलता पञ्जरविधृतापि विधृता means caged okay प्रथमतः बन्धनम् इत्युक्तवान् इदानीं तत्र पञ्जरो नाम cage तत्र विधृतापि अपक्रामति you just jump out okay so कथं तत्र इदानीं तत्र लाकर् इत्यादिकम् उच्यते खलु सर्वं तदेव इति उद्दामदर्प you can put various detectors etc okay all the signals there will be some fellow who will find hack see उद्दामदर्पभट सहस्रोल्लासित hundreds of security fellows are there आसीलता पञ्जरम् असीलता इत्युक्तौ तत्र एवं रूपकम् असि एव लता
Asihi sword. Sword. See, Asihi not sword. Tatra lata is just something which is completely surrounding. Itasmin arthe creeper. Lata shabdena abhidhiyate. Tatra asilata panjara vidhritapi. Esha tatra sthapita. Tathapi apakramati. She escapes out. Vidhrita means tied. Tied up. Okay? Caged. Ityapi vaktum shakyate. Put inside that. इदानीं तत्र उच्यते विधृतम् इत्यपि उच्यते. See, that which is bound इत्यस्मिन् वक्तुं शक्यते. इदानीं तत्र वेदेपि वर्तते. विधृता इयम् इत्युक्तौ तत्र ग्रहाः सञ्चरन्ति. केन इमे विधृताः भवन्ति. They are bound to move in particular way. The binding उच्यते खलु विधृतं. See, supported, bound इति अस्मिन् अर्थे विधृतं. विशेषेण धृतं विधृतं. Okay? धृतम् is supported. धरणम् इत्युक्ते खलु. अत एव एषा भूमिः धरणी इत्युच्यते. सर्वान् धारयति. धारणात् धर्म उच्यते. धृधातोः यते. विधृतापि अपक्रामति. अनन्तरं दर्पभटः तत्र दर्पभटः see uddamadarpabhata iti. These bhata is soldiers. Okay, so they can show their pride in their talents. Jasmin arthe ete sarve pradarshyitum yesham samarthyam asti. Tadrishaha darpayuktaha bhataha. उत्तम इत्युक्ते Uncontrollable. पूर्वमेव आसीत् खलु उत्तमदर्पश्वयथो. So this these fellows can see like our US police. Mada jala durdinandhakara gajaghata ghana paripalita prapalayate. Atra एवं अस्य अभिप्रायः दुर्दिनम् इति कदा व्यवहारः भवति? मेघच्छदिनं मेघाः सन्ति चेत् सूर्यः न दृश्यते. एकं प्रश्नमस्ति. यद्दिनं दुर्दिनं नास्ति तद्दिनं दुर्दिनं मम इति कश्चन अब्रवीत्. यद्दिनं दुर्दिनं नास्ति तद्दिनं दुर्दिनं मम इति. इदानीं कश्चन पुरोहितः अब्रवीत्. So दुर्दिनम् इत्युक्तौ यदा इदानीं प्राणः प्रयाति तद्दिनं दुर्दिनं. तस्मिन्नेव दिने अनेन किञ्चित् लभ्यते. अतः यद्दिनं दुर्दिनं नास्ति तद्दिनं दुर्दिनं मम. क्लौडी डे अपि दुर्दिनम् उच्यते. अस्मिन् दिने आतपः. This is something which was so the amount of joy that these fellows have. I went to Copenhagen. The moment they see sunlight, they rejoice that they have. Unbelievable. Today it is going to be a sunny day. सर्वत्र तथा एव भवति महोदय. See, we can't find one single day without sun. See, Durdinandhakara Gajagana Ghata Paripalitapi iti kathayati. Tatra Madajala Durdinandhakara Gajaghana Ghata
इदानीं दुर्दिनान्धकारस्य उपमात्मम् दुर्दिने यथा अन्धकारः मदजल इति तत्र गजात् यत् स्रवति तस्य तन्नाम तत्र गजघनघटा इत्यत्र this portion घटिता घटा means that which is associated with it ततः एव इदं स्रवति मदजलम् तत् परिपालितापि प्रपलायते I think it is just to say that even if you keep it in very dark space it will find a way to go out इति एतत् सूचयितुम् एवं वर्णयति अनन्तरं पश्यतु न परिचयं रक्षति नाभिजनमीक्षते न रूपमालोकयते न कुलक्रमम् अनुवर्तते न शीलं पश्यति न वैदग्ध्यं गणयति न एतत् सर्वं सुलभमेव परन्तु प्रायः इदानीं समयः अतीतः अतः सकृत् अनन्तरं वेगेन पठामि इदानीं एतावता भवतु तिष्ठतु महोदय मदजलदूषणं